प्रधानमंत्री नरेंद्र मोदी स्वतंत्रता संबद्धस्य अमृत महोत्सवस्य विधास्यति शुभारंभम् अद्य साबरमत्याश्रमतः पदयात्रां हरितध्वज प्रदर्शन पुरस्सरम् समारभते महोत्सवोऽयम्। असौ तत्रत्य समुपस्थितान् जनान् अपि सम्बोधयिष्यति। क्वाड देशानां चतुर्भुजात्मक सुरक्षा वार्ताः सम्पादयितुं प्रधानमंत्री नरेंद्र मोदी अध्यन्तरजालं भविष्यति सम्मिलितः। भारत, जापान, ऑस्ट्रेलिया, संयुक्त राज्य अमेरिका देशानाम् अध्यक्षाः भविष्यन्ति समुपस्थिताः। अत्र कोविड-19 इत्येतत् सम्बद्धान् विषयान् समेत्य हिन्द प्रशान्त महासागरीय क्षेत्रपराः विषयाः अत्र भवेयुः चर्चिताः। भारते अन्य देशानाम् अपेक्षया कोरोना प्रतिरोधि सूच्यौषध प्रयोगः द्रुततरोऽस्ति जायमानः। साम्प्रतं यावत् 6,00,000+ संख्याकाः जनाः सन्ति एतत् सूच्यौषधलाभान्विताः। सप्ताहात्मकः परम् आगम निर्गमरोधा देशः वर्तते साम्प्रतं महाराष्ट्रे। पश्चिम बंगाले ममताघात विषयम् आलक्ष्य आरोप प्रत्यारोपपरा राजनीतिः समेधते। तृणमूल कांग्रेस बीजेपी उभाभ्याम् अपि दलाभ्याम् विहिता अभ्यर्थना। ततः केन्द्रीय निर्वाचनायोगेन राज्याधिकारिणः सन्ति प्रतिवेदनाय परिपृष्टाः। अथ क्रीडावार्तासु भारतम् इंग्लैंड देशं चान्तरा 25-20 प्रतियोगितायाः प्रथमा स्पर्धा अद्य अहमदाबादे क्रीडिष्यते। अभिवादे, अहमस्मि नारायण दत्त मिश्रः। अत्र भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणेऽस्मिन्। अथ विस्तृतीकृताः वार्ताः। प्रधानमंत्री नरेंद्र मोदी स्वामी चिद्भवानंद विहित व्याख्यान्वितायाः श्रीमद्भगवद्गीतायाः किंडल फलकपरं संस्करणं ह्यः प्राकाशयत्। अत्रावसरे प्रधानमन्त्रिणा मोदिना कार्यक्रमे युवजनान् सम्प्रेरयितुं सन्दिष्टं यत् तेषु ई-बुक्स रूपं पुस्तकपठनं प्रसिद्धिपथमस्ति प्राप्नुवत्। अतः अनेन प्रकल्पेन गीतायाः सुविचारैः सहापि आधिक्येन स्यात् संयोगः तेषां समेषामपि युवजनानाम्। E-books are becoming very popular, especially among the youth. Therefore, this effort will connect more youngsters with the noble thoughts of the Gita. Friends, this e-book will also deepen the connect between the eternal Gita and the glorious Tamil culture. The vibrant Tamil diaspora spread globally will be able to read it easily. इह कार्यक्रमे प्रधानमन्त्रिणा प्रोक्तं यत् कोरोना काले भारतेन समग्रोऽपि संसारः स्वीय साहाय्येन वर्तते यथाशक्ति उपकृतः। अत एव कोरोना प्रतिरोधि सूच्यौषधं प्रति देशं प्रदाय भारतमस्ति सदैव कोरोना रोधि युद्धे प्रबल योद्धित्वं प्रदर्शयत्। इह कार्यक्रमे आत्मनिर्भर भारतस्य स्वरूपं प्राप्तुं मानवतां च परिभाषयितुं गीतायाः अध्ययनम् अत्यावश्यकम् इति प्रतिपाद्य तेन गीताध्ययनं तदीय व्याख्यानादिकं च बहु प्रशंसितम्। At the core of Atmanirbhar Bharat is to create wealth and values not only for ourselves but for the larger humanity. We believe that an Atmanirbhar Bharat is good for the world. In the recent past, when the world needed medicines, India did whatever it could to provide them. Our scientists worked in a quick time to come out with vaccines. And now, India is humbled that vaccines made in India are going around the world. We want to heal as well as help humanity. This is exactly what the Gita teaches us. प्रधानमन्त्रिणा इह एतदपि प्रोक्तं यत् महात्मा गान्धी भवेत्
वा लोकमान्य तिलकः भवेत् सर्वेऽपि गीतायाः प्रभाविताः सन्ति। स्वकीये सम्बोधने प्रधानमन्त्रिणा उक्तं यत् गीता अस्मभ्यं शक्तिं प्रयच्छति येन वयं कस्याः अपि समस्यायाः निवारणं कर्तुं सर्वथा समर्थाः। The world is fighting a tough battle against a once-in-lifetime global pandemic. The economic and social impacts are also far-reaching. In such time, the power shown in the Srimad Bhagavad Gita becomes ever relevant. It could provide strength and direction to once again emerge victorious from the challenges humanity faces. In India, we saw many instances of this. Our people-powered fight against COVID-19, the outstanding spirit of the people, the courage of our citizens. One can say that behind this are glimpses of what Gita highlights. देशस्य स्वतन्त्रतायाः आगम्यमानं गौरवपूर्णं 75-वर्षपूर्त्यवसरम् अमृतमहोत्सवरूपेण आमानयितुं प्रधानमन्त्री नरेन्द्र मोदी अद्य गुजरातस्य साबरमती तटात् विधास्यति एतत् समनुष्ठानसमारम्भम्। वस्तुतः देशस्य सर्वेषु राज्येषु अमृतनामायं महोत्सवः भवेत् समायोजितः इति विशेषः। एतत् कार्यक्रमविशेषे स्वतन्त्रता जागृतिपराः प्रस्तुतयः अपि अनुष्ठास्यन्ते। भारतीय दूतावासेषु अपि महोत्सवोऽयं स्यात् समायोजितः। 12 मार्च दांडी यात्रा की तारीख है जो 5 अप्रैल तक पूरी हुई है। गुजरात राज्य के 81 नौजवान इस यात्रा को पूरा करेंगे और दूसरा ग्रुप एक और 81 लोगों का होगा जिसमें लगभग 11 राज्य के लोग हैं। वो 75 किलोमीटर की यात्रा करेगा जो साबरमती से नाडियाड तक की होगी। देश के 75 प्रमुख स्थानों पर सभी राज्यों में ये कार्यक्रम आयोजित किए जा रहे हैं। प्रधानमंत्री नरेन्द्र मोदी अद्य क्वाड क्षेत्रम् अर्थात् चतुर्भुजात्मकं सुरक्षास्तरम् आप्तुं समायोजिते हिंद प्रशांत क्षेत्रीय नेतॄणां शिखर सम्मेलने सम्मिलितो भविष्यति। अवधेयास्पदम् इदं यत् क्वाड देशेषु भारत, ऑस्ट्रेलिया, जापान, संयुक्त राज्य अमेरिका देशाः सन्ति सम्मिलिताः। अस्मिन् सम्मेलने क्वाड नेतारः वैश्विक विषयान् समाश्रित्य चर्चां करिष्यन्ति। वस्तुतः हिंद प्रशांत महासागरीय क्षेत्रं विकासयितुम् इमे देशाः पारस्परिक सहयोगस्य व्यावहारिक क्षेत्राणि समग्राणि अधिकृत्य विचारान् परस्परं संभाजयिष्यन्ति। पश्चिम बंगाले मुख्यमन्त्रिपदासीनां ममता बनर्जीम् आश्रित्य तत्रापि नन्दीग्रामपरे तदीयाघात विषये जायमान राजनीति प्रपञ्चं चाभिलक्ष्य अन्ततः केन्द्रीय निर्वाचनायोगेन राज्यस्य शीर्षस्थाधिकारिणः सन्ति प्रतिवेदनं प्रस्तोतुम् आदिष्टाः। बंगालक्षेत्रीयेण भाजपा इत्येतत् दलेन उच्यते यत् ममताम् आलक्ष्य आरोपिताक्रमणस्य न कोऽपि प्रत्यक्षदर्शी आप्यते। वस्तुतः नन्दीग्रामस्य जनाः दोषिणः इति वक्तव्येन अपमानिताः जायमानाः तत्रत्याः एव नागरिकाः। अधिराष्ट्रं कोविड संक्रमणात् स्वास्थ्यमाप्तवतां संख्या प्रतिशतं 97मितास्ति जाता। परं केषुचित् राज्येषु कोविड परं संक्रमणम् एधमानमेव। अतः 5 राज्यानाम् अधिकारिभिः सह केन्द्रप्रशासनं समुपवेशनमस्ति समायोज्यमानम्। साम्प्रतं यावत् प्रधानमन्त्रिणः प्रधानसचिवेन सह स्वास्थ्यसचिवानां वारत्रयमुपवेशनं वर्तते अनुष्ठितं गतम्। देशे तावत् 60,00,000-2,00,000 जनाः कोरोना प्रतिरोधि सूच्यौषध प्रयोक्तारः साम्प्रतं यावत् अभवन्। कोरोना संक्रमण विषयं प्रामुख्येन विचारयितुं जनाः स्वास्थ्यमन्त्रालयेन वर्तन्ते परामृष्टाः। केन्द्रीय गृहमन्त्रालयं गृहमन्त्रिणम् अमित शाहं च आश्रित्य सामाजिकान्तर्जालफलकेषु दिग्भ्रामकवार्ताः प्रसारण प्रकरणे साम्प्रतं गृहमन्त्रालयेन सामाजिकनेता साकेतः गोखलेः वर्तते तर्जितः। गृहमन्त्रालयानुसारं तेन साकेतेन दुर्भावसमाश्रयणपूर्वकं ट्वीट सन्देशाः दिग्भ्रामकस्वरूपं प्रदाय आसन् प्रसारिताः।
गृहमन्त्रालयेन एतद्विषये साम्प्रतम् एकैकशः ट्वीट् सन्देशं विधाय सर्वं तथ्यं वस्तुतः सम्प्रकाशितम्। महाशिवरात्रिपर्वणः शुभे अवसरे प्रथम प्रमुख स्नान समायोजनेन सममेव हरिद्वारे कुम्भमेलकस्य सञ्जातः समारम्भः। हर की पौड़ी इत्यत्र विविध संप्रदायानां साधुभिर्विहितं ह्यः स्नानम्। ह्यः प्रातः कालादेव लक्षाधिकैः जनैः सश्रद्धं तत्र हरिद्वारस्थे गंगातटे विहितम् अवगाहनम्। उत्तराखण्डस्य नूतन मुख्यमन्त्रिणा तीरथ सिंह रावतेनापि साधुभिः सहैव हर की पौड़ी इत्यत्र सश्रद्धं विहितं स्नानम्। तेन पुष्पवृष्ट्या तत्रत्याः साधवः अपि सत्कृताः। तावत् बहुदिवसेभ्यः पश्चात् पुनरपि धर्मनगरे हरिद्वारे सनातन परम्परायाः दृश्यानि सर्वैः साक्षात् कृतानि, यानि बहुदिवसेभ्यः जनैः प्रतीक्ष्यन्ते स्म। कुम्भमेलकं सामाजिकदौर्यादि नियमपालनपूर्वकं समायोजयितुं प्रशासनं तावत् अजस्रं प्रयतते। तत्र समेऽपि सम्बद्धनियमाः समुद्घोष्यन्ते, अथ एतदर्थं सुरक्षाबलमपि सर्वथा वर्तते तत्परम्। प्रधानमन्त्रिणः अत्यन्तलोकप्रियस्य परीक्षा पे चर्चा इति कार्यक्रमस्य चतुर्थसंस्करणम् अस्मिन् मासे एव आयोजितं भविष्यति। कार्यक्रमम् इमम् अभिलक्ष्य छात्रेषु प्रभूतोत्साहः दरीदृश्यते। नैके छात्राः कार्यक्रमे सम्मिलितुं पञ्जीकरणं कुर्वन्तः सन्ति। अस्मिन् वर्षे प्रथमवारं शिक्षकाः, मातरः, पितरः, पालकाश्चापि अध्यन्तर्जालीये कार्यक्रमे सम्मिलिताः भविष्यन्ति इति विशेषं तथ्यम्। संयुक्तराज्यामेरिकीय राष्ट्रपतिना जो बाइडेन इत्यमुना कोरोनापद रोगं विरुध्य प्रवर्तमाने संघर्षे 90,000,000 $, मूल्यात्मक संरक्षात्मक पत्रे हस्ताक्षरं विहितम्। तद्देशीय इतिहासे बृहत्तम पत्रमिदम्। एतन्माध्यमेन संकटाभिमुख जनसहयोगे व्यापारिभ्यः, राज्यनगरेभ्यश्च वित्तीय सहायता लब्धा। एतदन्तर्गतं नागरिकेभ्यः $1400 मूल्यं प्रदाय सहयोगो भविता। अवसरे अमुष्मिन् राष्ट्रपतिना जो बाइडेन अद्य देशं सम्बोधयति। भारतम् इंग्लैंड देशं चान्तरा 25-20 स्पर्धानाम् आद्या स्पर्धा अद्य प्रभृति आरभते। इंग्लैंड दलम् अधुना 20-20 दलीयमानाङ्कने प्रथमे स्थाने राजते। अपरत्र भारतीयं दलं तु सम्प्रति अत्र तृतीयं स्थानं बिभर्ति। तावत् उभाभ्यां दलाभ्याम् एतद्वर्षान्ते समायोक्ष्यमाणं विश्वचषकं प्रति सर्वथा अवधानं प्रदाय स्वीया सन्नद्धता आसु स्पर्धासु समीक्षिष्यते इति विशेषः। एतत् वार्ता संस्करणं सम्पद्यते अधुना। अभिनववार्ताः पुनरादाय समुपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्।